सुतम् एकं समयं भगवान् सावध्यं विहरति जेतवने अनाथपिण्डिकस्य आरामे अथको अन्यतरा देवता अभिक्कन्तायरत्या अभिक्कन्तवण्णा केवलकप्पं जेतवनम् ओभासेत्वा येन भगवा उपसङ्कमित्वा भगवन्तम् अभिवादयित्वा एकमन्तम् अट्ठासी एकमन्तम् हिताखो सा देवता भगवन्तम् गाथाय अज्झभाति। बहुदेवा मनसा च मङ्गलानि अचिन्तयन् आकण्ठमानसोत्थानम् ब्रूहि मङ्गलमोत्तमम् ब्रूहि मङ्गलमोत्तमम् ब्रूहि मङ्गलमोत्तमम् असेवना च बालानाम् पण्डितानाम् च सेवनाम् पूजा च पूजनीयानाम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् पतिरूपदेशवासो च भोगे च कथ पुण्यता आत्तसम्मा फणिदी च एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् बाहु सचं च सिक्कं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् उपस्थानम् उत्तदारस्य सङ्गहो अनाकुलाचकं मन्ता एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् एतं मङ्गलमोत्तमम् दानं च धम्मचर्या च ज्ञातकानं च सङ्गहो अनवज्जानि कम्मानि एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् आरति विरति पापा मज्जपाना च संयमो अप्रमादो च धम्मेषु एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् काररो च निवातो च सन्तुष्टि च कथन्युता कालेन धम्मश्रवणम् एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् खण्डी च सोवच सदा समरानं च दर्शनम् कालेन धम्मसागच्छ एतं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् एकं मङ्गलमोत्तमम् तपो च ब्रह्मचर्यं च आर्यसौचानदर्शनम् निर्माणसच्चिक्रिया च एतं
सानिकत्वान सर्वथम् अपराजिता सर्वथ स्तुतिं गच्छन्ति तं ते सर्वमङ्गलमुत्तमन्ति ते सर्वमङ्गलमुत्तमन्ति ते सर्वमङ्गलमुत्तमन्ति एवं मे सुतम् एकं समयं भगवान् सावध्यं विहरति जेतवने अनाथपिण्डिकस्य आरामे अथको अन्यतरा देवता अभिक्कन्ताय रत्या अभिक्कन्तवण्णा केवलकप्पं जेतवनम् ओभासेत्वा येन भगवा उपसङ्कमित्वा भगवन्तम् अभिवादयित्वा एकमन्तम् अट्ठासि एकमन्तम् हितार्थो सा देवता भगवन्तम् गाथाय अज्झभासि बहुदेवा मनसा च मङ्गलानि अचिन्तयन् आकण्ठमानसोत्थानम् द्रोहि मङ्गलमुत्तमम् द्रोहि मङ्गलमुत्तमम् द्रोहि मङ्गलमुत्तमम् असेवना च बालानां पण्डितानां च सेवनाम् पूजा च पूजनीयानाम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् पतिरूपदेशवासो च भोगे च कथ पुण्यता आत्तसम्मा फणिदी च एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् बाहु सचं च सिक्कं च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् मातापितु उपस्थानम् उत्तदारस्य सङ्गहो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् दानं च धम्मचर्या च ज्ञातकानं च सङ्गहो अनवज्जानि कम्मानि एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् एतं मङ्गलमुत्तमम् आरति विरति पापा मज्जपाना च संयमो अप्रमादो च धम्मेषु एतं मङ्गलमुत्तमम् एकं मङ्गलमुत्तमम् एकं मङ्गलमुत्तमम् काररो च निवातो च सन्तुष्टि च कथंयुता कालेन धम्मश्रवणम् एतं मङ्गलमुत्तमम् एकं मङ्गलमुत्तमम् एकं मङ्गलमुत्तमम्
रक्षन्ति तं ते सर्वमङ्गलमुत्तमम्